श्री गणेशाय नमः आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते सप्ताश्वरथमारूढं प्रचण्डौ कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुणैश्च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृहिन्तं तेजःपुञ्जैश्च वायुमाकाशमेव च प्रभुञ्च सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्धुकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगत्कर्तारं महातेजःप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठै नित्यं ग्रहपीडाप्रणाशनं अपुत्रो लभते पुत्रं दरिद्रो धन्वान् भवे आमिषं मधुपानैश्च यः करोति रविर्दिने सप्तजन्म भवेद्रोगे प्रतिजन्म दरिद्रता श्रीतैलमधुमांसानि यस्तज्जेतु रविर्दिने न व्याधि शोकदारिद्र्यं सूर्यलोकं स गच्छते श्री गणेशाय नमः ॐ प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैहिकेयं करालास्यं लोकनाम भयप्रदं नीलाम्बर शिरः पातु ललाटं लोकवन्दितः चक्षुषि पातु मे राहु श्रोत्रे स्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनु कण्ठौ मे कठिनाङ्घ्रिकः भुजङ्गेषो भुजो पातु नीलमाल्यम्बरः करो पातु वक्षस्थलं मन्त्रे पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरु मे सुरपूजितः स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फो गृहपतिः पातु पादो मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठन्त्यनुदिनं नियतः शुचिः सन प्राप्नोति कीर्तिमतुल्यां श्रियं वृद्धिमायुररोग्याम् आत्मविजयं च हि तत्प्रसादा श्री गणेशाय नमः श्री केतवे नमः मुनीन्द्रसूत तत्त्वज्ञः सर्वशास्त्र विशारदः सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमं शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्याद गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा आद्य करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्ष षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैतो महाक्रूरः सर्वोपद्रवकारकः पर्वकाले पीडयन्ते दिवाकर निशाकरो नाम द्वादशकं स्तोत्रं केतोरे तन्महात्मनः पठन्ति एन्वहं भक्त्या केतुः प्रसीदते पुलुक्थ धान्ये विखिले षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः नीलं घटैश्च संस्थाप्य दिवाकर निशाकरो केतुञ्च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां
कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापये दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरौ प्रेता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री गणेशाय नमः। ग्रहणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हर्तुमेरविः रोहिणीः सुधामूर्तिः सुधागात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हर्तुमे विदुः भूमिपुत्रो महातेजा जगतां भयकृत्सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हर्तुमे कुजः उत्पातरूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हर्तु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हर्तु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदश महामतिः प्रभुस्ताराग्रहणाञ्च पीडां हर्तु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचरः प्रसन्नात्मा पीडां हर्तु मे शनिः महाशीरा महावक्त्रो दीर्घदंष्ट्रो महाबलः अतनुश्चोर्ध्वकेशश्च पीडां हर्तु मे तमः अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः उत्पातरूपो जगतां पीडां हर्तु मे शिखिः। श्री गणेशाय नमः। ॐ नमो मार्तण्डनाथाय स्थाणवे परमात्मने भैरवाय सुभीमाय त्रिधाम्नेश नमो नमः मृतोद्धारणदक्षाय गर्भोद्धरणहेतवे तेजसां केतवे तुभ्यं हेतवे जगतामपि हिरण्यगर्भरूपाय धिप्रणोदाय ते नमः ओङ्कारभ्याहृतिस्थाय महावीराय ते नमः वीरेशाय नमस्तुभ्यं क्षेत्रेशाय नमो नमः वेदार्थाय च वेदाय वेदगर्भाय शम्भवे विश्वामित्राय सूर्याय सूरये परमात्मने महाभैरवरूपाय भैरवानन्ददायिने द्विविध्वान्तध्वंसाय महामोहविनाशिने मायान्धकारनाशाय चक्षुस्तिमिरभञ्जिने मन्त्राय मन्त्ररूपाय मन्त्राक्षरविचारिणे मन्त्रवाच्याय देवाय महामन्त्रार्थदायिने यन्त्राय यन्त्ररूपाय यन्त्रस्थाय यमाय ते यन्त्रैन्यन्त्रैन्यमैर्मिनां फलदाय च अज्ञानतिमिरध्वंसकारिणे क्लेशहारिणे महापातकहत्रे च महाभयविनाशिने भयदाय सुशीलाय भयानकरवाय ते भत्साय च रौद्राय भीताभयप्रदायिने तेजस्वि तेजरूपाय चण्डायोग्राय ते नमः बीजाय बीजरूपाय बीजभर्गाय ते नमः क्रोधभर्गाय देवाय लोभभर्गाय ते नमः महाभर्गाय वैतुभ्यं ज्ञानभर्गाय ते नमः घोरभर्गाय ते तुभ्यं भीतिभर्गाय ते नमः सुशोकाय विशोकाय ज्ञानभर्गाय ते नमः तत्त्वभर्गाय देवाय मनोभर्गाय वै नमः दारिद्र्यदुःखभर्गाय कामभर्गाय ते नमः हिंसाभर्गाय तामिश्रभर्गाय जगदात्मने अतिदुर्वासनाभर्ग नमस्ते भैरवात्मने।